नमस्काराः मित्राणि। विगते पाठे असिद्धपदत्राभात् इति सूत्रं व्याख्यायमानम् आसीत्। तत्र सूत्रे आ भात् इति उभे पदे व्याख्याते यस्य अर्थः संजातः पादसमाप्तिपर्यन्तम्, अर्थात् षष्ठाध्यायस्य चतुर्थपादस्य समाप्तिपर्यन्तम् अयम् अधिकारो वर्तते। किमारभ्य इत्याकांक्षायाम् अस्मादेव सूत्रात् उपरि इति वक्तव्यम्। यतोहि उपस्थितम् इदं सूत्रम् उपस्थितत्वात् पूर्वावधिः इदमेव सूत्रं ग्राह्यम्। अतः अर्थो भवति इत ऊर्ध्वम् आपाद परिसमाप्तेः विहितं कार्यम् इति अध्याहरणीयम् द्वे पदे। तेन च अर्थो भवति इतः ऊर्ध्वम् आपाद परिसमाप्तेः विहितं यत् कार्यं तत् उच्यते आभीयम्। तत् आभीयम् किं भवति? असिद्धवत्। अनेन सूत्रेण असिद्धवत्वाति देशो विधीयते। आभीयं कार्यम् असिद्धवद् भवति, प्रवृत्तम् अपि अप्रवृत्तवद् भवति। कुत्र भवति इति आकांक्षा वर्तते। आभीयं कार्यं कस्मिन् कार्ये किं कार्यं प्रति असिद्धं भवति इत्यपि वक्तव्यम्। तत्र उक्तम् अत्र सूत्रे अत्र इति पदं वर्तते। असिद्धवत् अत्र आ भात् चत्वारि पदानि सूत्रे सन्ति। अत्र इति सप्तम्यन्तम् अव्ययम् सप्तम्या स्त्रल् इति सूत्रेण विहित त्रल् प्रत्ययान्तम् अव्ययम् वर्तते। सप्तमी च शास्त्रकृद्भिः निमित्तसप्तमी मता वर्तते। अतः अत्र इत्यस्य अर्थः जायते इदं निमित्तकं यत् आभीयं कार्यम्। तन्निमित्तके अन्यस्मिन् आभीये कार्ये कर्तव्ये कृतम् आभीयं कार्यम् असिद्धवत् भवति। एवं च द्वयोः आभीययोः समानाश्रयत्वं ज्ञायते। यस्मिन् आभीये कार्ये असिद्धवत्वम् आरोपणीयं तदपि आभीयम्। यस्मिन् च कार्ये कर्तव्ये असिद्धवत्वम् अतिदेष्टव्यं तदपि समानाश्रयं स्यात्। द्वे अपि आभीये कार्ये समानाश्रये भवतः। द्वयोः अपि आभीययोः कार्ययोः निमित्तं यदि एकं भवति तदा आभीये कार्ये कर्तव्ये कृतम् आभीयं कार्यम् असिद्धवद् भवति। अयं सूत्रस्य अर्थः निर्गलितः। अवगतः सूत्रार्थः सम्यक् रूपेण। तदेव वृत्तौ उक्तम् इत ऊर्ध्वम् अस्मात् सूत्रात् उपरि आपाद परिसमाप्तेः षष्ठाध्यायस्य चतुर्थपाद समाप्तिपर्यन्तं विहितं यत् कार्यं तत् आभीयम्। समानाश्रये तस्मिन् कर्तव्ये अयम् अर्थः अत्र इति निमित्त सप्तम्यन्तेन पदेन लब्धः। समानाश्रये समान निमित्तके तस्मिन् आभीये कार्ये कर्तव्ये तत् आभीयं कृतं कार्यम् असिद्धं स्यात् इति बुकः असिद्धत्वात् उवङि प्राप्ते।
यह प्रयोगः व्याख्यायते बभूव तत्र बभूव अ इत्यस्यां दशायां जातः यः बुगागमः भुवो भुग् लुङ् लिटो इति सूत्रेण बुगागमो विहितः सः बुगागमः आभीयः स च अन्यस्मिन् आभीये कार्ये अचिष्णु धातु ब्रुवां योरियङमङ्गौ इति उवङादेश रूपे कर्तव्ये असिद्ध पदत्राभात् इति सूत्रेण असिद्धो यदि स्यात् तर्हि भुगागमस्य असिद्धत्वे वकारः व्यवधानं न स्यात् अचः अकारस्य धातोः भूशब्दस्य च मध्ये वकारः व्यवधानं न स्यात् तर्हि व्यवधानाभावे अजब व्यवहित पूर्वस्य भूधातोः उकारस्य अचिष्णु धातु ब्रुवां योरिङमङ्गौ इत्यनेन उवङ् आदेशः स्यात्। तदा किं कर्तव्यम्? अत्र उवङादेशस्तु न इष्टः, अतः तन्निवारणाय भगवता वार्तिकृता वार्तिकम् इदम् उक्तम्। उग्युटा वुवङ्यणोः सिद्धौ वक्तव्यौ। असिद्ध पदत्राभात् इति सूत्रेण प्राप्तस्य असिद्धवत्वस्य निषेधः अनेन वार्तिकेन क्रियते। बुक् च युट् च उग्युटौ एतौ आगमौ बुगागमस्तु भुवो भुग् लुङ् लिटोः अनेन सूत्रेण विहितः एवं युडागमः अग्रे वक्ष्यते दीङो युडचि किङिति इति सूत्रेण। एतौ आगमौ इमे कार्ये असिद्धे न भवतः। किं प्रति असिद्धे न भवतः? क्रमशः बुगागमः असिद्धो न भवति उवङि कार्ये कर्तव्ये एवं युडागमः असिद्धो न भवति यणि कार्ये कर्तव्ये। बुगागमः उवङि कर्तव्ये असिद्धो न भवति अपितु सिद्ध एव भवति एवं युडागमः यणि कर्तव्ये असिद्धो न भवति सिद्ध एव भवति। तेन बभूव इत्यत्र बुगागमस्य असिद्धत्वाभावे वकारः व्यवधानं वर्तते भूधातोः अचः अकारस्य च मध्ये, अतः वकारस्य व्यवधाने उवङ् आदेशः अत्र न भवति। एवं च बभूव अ वर्ण सम्मेलने बभूव इति रूपं सिद्धं संजातं लिटि लकारे भूधातोः प्रथम पुरुषैक वचने। तथैव प्रथम पुरुष द्विवचने लिटः स्थाने तसादेशे तसः स्थाने परस्मै पदानां ङलतुषु स्थल तुषणल्बमाः इति सूत्रेण अतुषादेशे सर्वादेशे पूर्ववत् बुगागमादि कार्येषु कृतेषु बभूव अतुष इति सिद्धौ सत्यां वर्ण सम्मेलने बभूवतुस् इति रूपं पदान्तत्वात् सकारस्य ऋत्वे विसर्गे बभूवतुः इति रूपं सिद्धम्। एवमेव प्रथम पुरुष बहुवचने लिटः स्थाने झौ झेः उषादेशे सर्वादेशे तथैव बुगागमादि कार्येषु कृतेषु बभूव उस वर्ण सम्मेलने बभूवुस् ऋत्वे विसर्गे बभूवुः इति रूपं सिद्धम्। मध्यम पुरुषैक वचने भूधातोर्लिटि लिटः स्थाने मध्यम पुरुषैक वचन विवक्षायां सिपि सिपः स्थाने थलादेशे लकारस्य संज्ञायां लोपे भू थ इति स्थितौ थस्य
इडागमो भवति। इडागमार्थं सूत्रं वर्तते आर्धधातुकस्येड् वलादेः। आर्धधातुकस्य षष्ठ्येकवचनान्तम् इट् प्रथमैकवचनान्तम् वलादेः इति षष्ठ्येकवचनान्तम् आर्धधातुकस्य इत्यस्य विशेषणम्। अतश्च सूत्रस्य अर्थः अस्ति बलादेः आर्धधातुकस्य इडागमो भवति। अयम् इट् आगमः टित् वर्तते, टित्वात् यस्य भवति तस्य आद्यवयवः संजायते। भू थ इत्यत्र आर्धधातुक संज्ञकः प्रत्ययः वर्तते थ, लिट् च लिडादेशस्तिङ् आर्धधातुक संज्ञः स्यात् इत्यर्थकेन सूत्रेण थ प्रत्ययस्य आर्धधातुक संज्ञा वर्तते, तकारः वर्तते वल्, अतः थ प्रत्ययः वलादिः वर्तते। वलादिः यः आर्धधातुक प्रत्ययः थः तस्य अनेन सूत्रेण इडागमो भवति। टित्वात् सः आद्यवयवो भवति, अतः भू इथ इति रूपं जायते। तदनन्तरं पूर्ववत् बुकी आगमे भूव इत्यस्य द्वित्वे पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे हलादिशेषे उकारस्य ह्रस्वे पुनः उकारस्य भवतेरः इति अकारादेशे भकारस्य अभ्यासे चर्च इति जस्त्वे बभूव इथ वर्ण सम्मेलने बभूविथ इति रूपं सिद्धम्। एवं मध्यम पुरुष द्विवचने थसः स्थाने अथुषादेशे बभूव अथुस् वर्ण सम्मेलने ऋत्वे विसर्गे बभूवथुः इति रूपम्। मध्यम पुरुष बहुवचने थ प्रत्ययस्य स्थाने अ इत्यादेशे अयमपि आदेशः अनेकाल्त्वात् सर्वादेशो भवति। कथं भवति इति सर्वं पूर्वं तत्र उक्तम्। अ आदेशे भुगागमादि कार्येषु कृतेषु बभूव अ वर्ण सम्मेलने बभूव इति रूपं सिद्धं भवति। एवमेव उत्तम पुरुषैक वचने मिपः स्थाने णलादेशे बभूव इति रूपम्। द्विवचने वसः स्थाने व आदेशे मसः स्थाने म आदेशे तयोः आर्धधातुकस्येड् वलादेः इत्यनेन वलादित्वात् आर्धधातुकत्वाच्च इडागमे इडागमानन्तरं भुगादि कार्येषु कृतेषु बभूविव बभूविम इति रूपं सिद्धं भवति। भूधातुः उगन्तः वर्तते, तस्मात् परः यः व प्रत्ययः म प्रत्ययः सः कित् संज्ञकः वर्तते। असंयोगात् लिट् कित् अग्रे वक्ष्यते सूत्रम्। असंयोगात् परः अपित् लिट् कित् स्यात्। अपित् लिट् वर्तते कः व प्रत्ययश्च म प्रत्ययश्च, अतः एतौ कितौ स्तः कित्वात् श्रिकः किति इति अग्रे वक्ष्यमाणेन सूत्रेण इतः प्रतिषेधः प्राप्तः अस्ति। श्रियः एकाचः उगन्ताच्च परयोः गित् कितोः इडागमो न भवति इति सूत्रस्य अर्थः। श्रिकः किति अस्य सूत्रस्य अर्थः कः। श्रियः एकाचः उगन्ताच्च परयोः गित् कितोः प्रत्यययोः इडागमो न भवति। अत्र भूधातुः एकाच् उगन्तः वर्तते, तस्मात् परः कित् प्रत्ययः वर्तते वः मः, तयोः इडागमस्य निषेधः प्राप्तः अस्ति। यद्यपि तथापि तं निषेधं बाधित्वा क्रादिनियमात् अत्र इडागमः प्रवर्तते। क्रादिनियमः अपि अग्रे वक्ष्यते।
क्रे श्री व्री व्री स्तु द्रु श्रु श्रुवो लिटि अनेन नियमेन लिटि प्रकृत्याश्रयः प्रत्ययाश्रयो वा यावान् इन निषेधः सः लिटि चेत् तर्हि क्रादिभ्यः एव नान्येभ्यः। अत्र भूधातुः वर्तते, सः क्रादिषु नास्ति, अतः क्रादि भिन्न भूधातोः परस्य वस्य मस्य च इडागमो भवति क्रादि नियमात्। अतः बभूविव बभूविम इति रूपाणि सिद्ध्यन्ति। एवं च लिटि लकारे सर्वाणि रूपाणि भवद्भिः साधितानि बभूव बभूवतुः बभूवुः बभूविथा बभूवथुः बभूव बभूव बभूविव बभूविमा। इदानीं कौमुद्यां यः लकाराणां क्रमः उक्तः तदनुसारं लुट् लकारः व्याख्यातव्यः। लुटि लकारे रूपाणि साधनीयानि तदर्थं प्रक्रम्यते, लुट् लकारो विधीयते। तदर्थं सूत्रं वर्तते अनद्यतने लुट्। अस्य अर्थः भविष्यति अनद्यतने अर्थे धातोर् लुट् स्यात्। जानन्ति भवन्तः धातोः इत्यस्य अधिकारः वर्तते, प्रत्ययः परश्च अनयोः अपि अधिकारः वर्तते, तेषां सूत्राणाम् अनुवृत्तिर्भविष्यति। किञ्च भविष्यति गम्यादयः इति सूत्रात् अत्र भविष्यति इति पदस्य अनुवृत्तिरस्ति। अत्र सूत्रे पदद्वयं वर्तते, अनद्यतने इति सप्तम्येकवचनान्तं, लुट् इति प्रथमैकवचनान्तं। लुट् प्रत्ययः विधेयः अस्ति। अनद्यतने इत्यस्य भविष्यति इत्यनेन सह अन्वयः। तर्हि अर्थः कः जातः? अनद्यतने भविष्यति काले या क्रिया तस्याः वाचको यो धातुः तस्मात् धातोः लुट् प्रत्ययः परः भवति। धातोः परः लुट् प्रत्ययः भवति। कदा भवति? यदा धातुः अनद्यतन भविष्यत कालिक क्रियावाचकः स्यात् तदा भवति। स एव अर्थः वृत्तौ उक्तः भविष्यत्यनद्यतनेऽर्थे धातोर् लुट् स्यात्। यथा वर्तमाने लट् इति सूत्रस्य अर्थः कृतः वर्तमान क्रियावृत्तेर् धातोर् लट् स्यात्। परोक्षे लिट् इत्यस्य अर्थः कृतः परोक्षानद्यतन भूतकालिक क्रियावाचकात् धातोर् लिट् स्यात्। तथैव अग्रे अग्रे अपि सूत्राणाम् अर्थो विधेयः ग्रन्थकारैः संक्षेपेण उच्यते। एकवारं विस्तरशः उक्तम्, अग्रे अग्रे स्वयं ज्ञातव्यम्। अनद्यतने लुट् सूत्रस्य अर्थः जातः अनद्यतन भविष्यत कालिकी या क्रिया तस्याः वाचको यो धातुः तस्मात् धातोर् लुट् प्रत्ययः भवति, स च परः भवति। अनेन सूत्रेण भूधातोः कर्तरि अर्थे लुट् लकारः क्रियते, तत्र ल इत्येव अवशिष्यते। सर्वेषु लडादिषु अनुबन्धलोपानन्तरं ल इत्येव अवशिष्यते। भू ल इति स्थितिः जाता। लकारस्य स्थाने परस्मैपदसंज्ञकः प्रथम पुरुषैकवचने तिप् प्रत्ययः आदेशो भवति। अनुबन्धलोपे तिः अवशिष्यते। तर्हि भू ति इति रूपं जातम्। ति प्रत्ययस्य तिङ्क्षित् सार्वधातुकम् इति सूत्रेण तिङ्त्वात् सार्वधातुक संज्ञा अस्ति।
स च सार्वधातुक प्रत्ययः कर्तरि अर्थे विहितः अस्ति। अतः कर्तरि शप् इत्यनेन कर्तर्थे सार्वधातुके परे तिपि परे धातोः शप् प्रत्ययः प्राप्तः अस्ति। तं प्राप्तं शपम् अपवादत्वाद् बाधित्वा लुटि लकारे तासि प्रत्ययः विधीयते। तदर्थं सूत्रं वर्तते स्यतासि नृलुटोः स्यश्च तासिश्च इति स्यतासि उत्तरेतरयोगद्वन्द्वः वर्तते। तत्र प्रथमादिवचनं समासात् अनन्तरं वर्तते। लृ इति शब्दस्य प्रथमैकवचने रूपं भवति आ च लुट् च इति लृलुटौ आ च लुट् च इति लृलुटौ तयोः लृलुटोः सप्तमी द्विवचनान्तम् इदं पदम्। अनेन सूत्रेण किं क्रियते धातोः इत्यस्य अधिकारः अस्ति। अतः धातोः स्य तासि एतौ प्रत्ययौ भवतः कदा भवतः क्रमशः लृ इति लकारे परे लुट् लकारे च परे। लृ शब्देन अत्र द्वयोः प्रत्यययोः ग्रहणम् द्वयोः सामान्य रूपं वर्तते लृ। अतः लृ शब्देन लृट् लकारस्यापि लृङ् लकारस्यापि ग्रहणं भवति। लृ इति लृङ् लृटोर् ग्रहणं स्वयं ग्रन्थकृता उक्तम्। लृलुटोः इत्यत्र लृ शब्देन लृट् लकारस्य लृङ् लकारस्य च उभयोः लकारयोः ग्रहणम् अस्ति। यतोहि तयोः उभयोः लृ इति रूपं सामान्यं वर्तते। लृटि टकारः अनुबन्धः लृङि नकारः अनुबन्धः तौ अनुबन्धौ विहाय उभयत्र लृ इति समानं रूपम् अस्ति। अतः रूप सामान्यात् लृ शब्देन तयोः द्वयोः लकारयोः ग्रहणं भवति। यद्यपि लकाराः त्रयः संजाताः द्वौ लकारौ द्विपदेन ग्राह्यौ एकश्च लुट् लकारः त्रयः लकाराः संजाताः एतेषु त्रिषु लकारेषु आगमौ द्वौ स्तः स्यश्च तासिश्च। अतः यथा संख्यम् अत्र कथं स्यात् शंका वर्तते न। निमित्तानाम् आदेशानां च संख्या साम्यं नास्ति संख्या वैषम्यम् अस्ति। अतः संख्या वैषम्ये कथं यथा संख्यं स्यात् इति आशंकायाम् अस्माभिः समाधातव्यं यत् लृ इति एकेन शब्देन द्वयोः लकारयोः ग्रहणम् अस्ति। तौ लकारौ अर्थौ स्तः शब्दस्तु वाचकः लृ इति वर्तते। एकः शब्दः लृ शब्दः अपरः शब्दः लुट् शब्दः। अनयोः शब्दयोः स्यतासि इति यौ प्रत्ययौ ताभ्यां प्रत्ययाभ्यां सह संख्या साम्यं ग्रहीतव्यम्। प्रत्ययौ द्वौ लकार बोधकौ च शब्दौ अपि द्वौ लृ इति एकः शब्दः लुट् इति अपरः शब्दः। तत्र यथा संख्यम् अन्वयः कर्तव्यः। लृ इति लकारे अर्थात लृ शब्द बोध्ययोः लृट् लृङ् लकारयोः परयोः स्यः प्रत्ययः भवति एवं लुटि लकारे परे तासि ही प्रत्ययो भवति। एवं यथासंख्यं क्रियते अन्वयः भवति। तो अत्र च लुट् लकारः अस्ति तस्मिन् लकारे परे धातोः भूधातोः तासि ही प्रत्ययो भवति। तासौ इकारः उच्चारणार्थः अस्ति ताश् इत्येव प्रत्ययः अस्ति।
तासी प्रत्यये कृते भूतास्ति इति रूपं जातम्। यथा शप विकर्ण तथा अयमपि तासी विकरणः अस्ति धातु प्रत्ययोः मध्ये जायमानत्वात्। धातोः स्यः तासी हेतौ प्रत्ययौ स्तो लृलुटोः परतः। अतएव वृत्तौ अपि लृ शब्दः एव गृहीतः। शबाद्यपवादः वादौ शपं बाधित्वा दिवादौ शनं बाधित्वा एवमेव अन्येष्वपि गणेषु तं तं विकरणं बाधित्वा अयं प्रत्ययो भवति। लृ लकारे परे स्यः लुटि लकारे परे ताशिः। तो ताशौ प्रत्यये कृते रूपं किं जातं भूतास्ति। अत्र तास् प्रत्ययस्य आर्धधातुक्षंज्ञा विधानार्थं सूत्रं वर्तते आर्धधातुकं शेषः। तिंशिद्भ्यः अन्यः धातोरिति विहितः प्रत्ययः एतत् संज्ञः स्यात्। धातु इत्यस्य अधिकारः वर्तते विहित पदाध्याहारः कर्तव्यः। अशेष पदेन अत्र सूत्रे उक्तात् अन्यः शेषो भवति। उक्तः कः उक्ताश्च तिङः शितश्च तिङ शित् सार्वधातुकम् इति पूर्वसूत्रेण सार्वधातुक संज्ञा कृता। तत्र तिङः शितः उक्ताः तेभ्यः यः अन्यः सः शेष पदार्थः। अतः शेष पदार्थः संजातः तिंशिद्भ्यः अन्यः। तिंशिद् भिन्नाः प्रत्ययाः ये धातोः इति उच्चार्य विहिताः। धातोः इति शब्दस्य उच्चारण पूर्वकं तिंशिद्भ्यः अन्यः यः प्रत्ययः विहितः सः प्रत्ययः भवति आर्धधातुक संज्ञकः। एतत् संज्ञा अर्थात आर्धधातुक संज्ञकः। तिंशित् सार्वधातुकम् इत्यनेन तिङां शितां च सार्वधातुक संज्ञा कृता। तान् विहाय धातोः इत्युच्चार्य विहिताः ये प्रत्ययाः सन्ति ते सर्वे प्रत्ययाः आर्धधातुक संज्ञकाः भवन्ति। यथा अत्र तासिः प्रत्ययः वर्तते तिंशिद्भ्यः अन्यः। तासिः न तिङ् वर्तते न शित् वर्तते किंच धातोः विहितः वर्तते स्यतासि लृलुटोः इति सूत्रे धातोः स्यतासि एतौ प्रत्ययो स्तः इति अर्थः उक्तः। धातोः इत्यस्य अधिकारः अस्ति। अतः धातोः इत्युच्चार्य विहितः प्रत्ययः कः तासिः सः तिंशिद्भ्यः अन्यः। तस्मात् कारणात् तासेः आर्धधातुक संज्ञा क्रियते। आर्धधातुक संज्ञा करणस्य फलं किम् उच्यते इट्। तास् प्रत्ययः वलादिः अर्थते तकारः वल् स आदिः यस्य स तास् वलादिः आर्धधातुक संज्ञा अपि कृता। अतः वलादिः यः आर्धधातुकः तास् प्रत्ययः तस्य आर्धधातुकस्येन वलादेः इति सूत्रेण इदागमो विधीयते। तित्वात् आदिर्भवति। एवं च रूपं किं जातं भू इतास्ति। इतास् प्रत्ययः संजातः इदानीम्। अयम् आर्धधातुक प्रत्ययः। अस्मिन् प्रत्यये परे इगन्तम् अङ्गं वर्तते भू इति। तस्य अङ्गस्य सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणः करणीयः। क्रियतां गुणः भू इत्यस्य गुणे भो इतास् इति रूपम् अवादेशे भवितास् इति रूपं जातम्। भवितास् इति रूपे ते ते प्रत्ययाः योजनीयाः तेन रूपसिद्धिर्भविष्यति लुटि लकारे। भवितास् इति रूपं तु सर्वत्र आगमिष्यति एव। भवितास् इति रूपं कथं संजातम् इति उक्तम्। भवितास् ति इति रूपं जातम्। इदानीं ति प्रत्ययस्य स्थाने डा आदेशः विधीयते। तदर्थं सूत्रं वर्तते लुटः प्रथमस्य डा रौ रसः।
डा रौ रस् एते क्रमात् स्युः। अत्रापि त्रयः आदेशाः सन्ति। डा रौ रस् एते त्रयः आदेशाः सन्ति। डाश्च रौश्च रश्च इति डारौ रसः। स्थानिनः के सन्ति? स्थानिनः सन्ति प्रथम पुरुष संज्ञकाः प्रत्ययाः लुडादेशाः। लुटः लुटः इत्यत्र स्थान षष्ठी वर्तते, अतः लुटः स्थाने यः आदेशः तेषु लुटः स्थाने ये आदेशाः तेषु आदेशेषु यः प्रथमः अर्थात प्रथम पुरुष संज्ञकः। प्रथम पुरुष संज्ञकाः आदेशाः के सन्ति? परस्मैपदे तिप् तस् झि आत्मने पदे त आतां ज एते षट् प्रत्ययाः सन्ति। अत्रापि प्रत्ययाः सन्ति षट्। त्रयः परस्मैपद संज्ञकाः प्रथम पुरुष संज्ञकाः, त्रयः आत्मने पदे प्रथम पुरुष संज्ञकाः षट् प्रत्ययाः सन्ति। तेषाम् आदेशाः सन्ति त्रयः डारौ रस् इत्येते। अत्रापि यथा संख्यं कथं निर्वाह्यम्, समाना संख्या नास्ति, संख्या वैषम्यम् अस्ति। अत्रापि ग्रंथकारैः समाहितं डारौ रसः इत्यत्र द्वन्द्वः अस्ति। द्वन्द्वानन्तरं पुनः डारौ रसश्च इति डारौ रसः इति एक शेषो विधातव्यः। एक शेषः वर्तते। स्वरूपाणाम् एक शेष एक विभक्तौ रामाश्च रामाश्च इति रामः, रामश्च रामश्च इति रामौ, रामौ च रामः, रामाश्च रामाश्च रामाः। तथैव डारौ रसश्च इति डारौ रसः। एवं च आदेशाः अपि षट् संजाताः। प्रथमस्य परस्मैपद संज्ञकस्य ये त्रयः प्रत्ययाः सन्ति तिप् तस् झि, तेषां त्रयाणां स्थाने डा रौ रस् एते त्रयः आदेशाः भवन्ति। एवं आत्मने पदे प्रथम पुरुष संज्ञकाः ये त्रयः प्रत्ययाः सन्ति त आतां झ, तेषां स्थानेपि क्रमशः डा रौ रस् एते आदेशाः भवन्ति। एवं क्रमेण अत्रापि निर्वाह्यम् यथा संख्यम्। अत्र परस्मै पदे प्रथम पुरुषस्य एकवचनं वर्तते तिप्, तस्य तिपः स्थाने लुटः प्रथमस्य डारौ रसः इति सूत्रेण डा इति आदेशो भवति तिपः स्थाने। डा यद्यपि डा इत्यत्र डकारस्य संज्ञायां लोपे आ इति अवशिष्यते, अतः अयमपि अनेकाल नास्ति। अनेकाल्त्वाभावात् कथं सर्वादेशो भविष्यति तिपः स्थाने। अयं डा आदेशः तिपः स्थाने सर्वादेशो भवति, न तु तिपः अन्त्यस्य इकारस्य भवति। अन्त्यस्य न भवति, अपितु पूर्णस्य तिपः स्थाने डा आदेशः भवति, सर्वादेशः। कथं भवति? डा इत्यत्र तु डकारस्य संज्ञायां लोपे अवशिष्यते एक एव अच्, एक एव वर्णः अल् आकारः। तर्हि कथं सर्वादेशः स्यात्? षित् अपि नास्ति, अनेकाल षित् सर्वस्य अनेकालः आदेशाः भवन्ति सर्वादेशाः, षितश्च आदेशाः भवन्ति सर्वादेशाः। तत्र वक्तव्यं यत् इदानीं डा प्रत्ययो नास्ति, सर्वादेशात् प्राक् डा प्रत्ययो नास्ति। प्रत्ययाभावात् डा इत्यस्य यः आदिः डकारः टवर्गः तस्य इत्संज्ञा कथं स्यात्? इत्संज्ञा न भविष्यति, इत्संज्ञायाः अभावे लोपो न भविष्यति। अतः डा इति
डकारं गृहीत्वा अनेकाल वर्तते। डकारः एकः अल्, आकारश्च एकः। डकारस्य संज्ञा केन सूत्रेण भवति? चूटु। चूटु इत्यस्य कः अर्थः? प्रत्याद्यौ चवर्ग टवर्गौ इतौ स्तः। प्रत्ययस्य आदिः यः टवर्गः तस्य भवति इति संज्ञा। डा इति प्रत्ययः नास्ति। प्रत्ययः भविष्यति कदा? यदा प्रत्ययस्य तिपः स्थाने सर्वादेशः डा भविष्यति, तदनन्तरं स्थानिबद्ध भावेन तिपि यत् प्रत्ययत्वं तत् प्रत्ययत्वं स्थानिबद्ध भावेन डा आदेशे आगमिष्यति, तदा अयं डा प्रत्ययः भविष्यति। तदनन्तरं तत्र डकारस्य संज्ञा भविष्यति। सर्वादेशात् अनन्तरं भविष्यति। सर्वादेशात् प्राक् डा आदेशः डित् नास्ति, डकारस्य संज्ञा लोपो न भवति। अतः अनेकाल्त्वात् अयं सर्वादेशो भवति इति एकः पक्षः। यथा तत्र अणल् विषये उक्तं शेखरकारादिभिः उच्यते नानुबन्धकृतम् अनेकाल्त्वम् इत्यत्र अनुबन्ध शब्दस्य अनुबन्धत्व योग्यतावान् अर्थः सा च योग्यता आदेशात् प्राक् अपि तत्र वर्तते एव। अतः यथा तत्र समाहितं प्रश्लेषेण तथैव अत्रापि डा आ इति प्रश्लेषेण समाधानं कर्तव्यम् इति अणलवत् एव वर्तते। अत्र तिपः स्थाने डा इति सर्वादेशः संजातः। डा आदेशे जाते किं रूपं जातं? भवितास् आ। डा प्रत्ययस्य डित्वं कृतं किमर्थं? टिलोपार्थं। यद्यपि टिलोपः भसंज्ञकस्य भवति तथापि डित्व विधान सामर्थ्यात् यदि टिलोपो न स्यात् तर्हि डित् करणम् अनर्थकं स्यात्। तस्य अन्यत् किमपि प्रयोजनं नास्ति, टिलोप एव प्रयोजनम् अस्ति। अतः भसंज्ञायाः अभावेपि अत्र भवितास् इत्यस्य भसंज्ञा तु नास्ति। स्वादिषु असर्वनामस्थानेषु प्रत्ययेषु यकारादिषु अजादिषु परेषु भवति भसंज्ञा। अत्र ते प्रत्ययाः न सन्ति। अतः भसंज्ञायाः अभावेपि भवितास् इत्यत्र यः टिः वर्तते, कः? भवितास् इत्यत्र टिः कः वर्तते? आस् इति। तस्य डा प्रत्ययस्य डित्व विधान सामर्थ्यात् लोपो भवति। यदेव उक्तं ग्रन्थकारेण डित्व सामर्थ्यात् अभस्यापि टेर् लोपः। तेह आस इत्यस्य लोपे कृते रूपं जातं भवित् आ वर्ण सम्मेलने भविता इति रूपं सिद्धम्। लुटि लकारे प्रथम पुरुषैक वचने भविता इति रूपं भवद्भिः संसाधितम्। अग्रे यानि रूपाणि तानि अग्रिमे पाठे संसाधयिष्यन्ते। अत्र अद्य अत्रैव विरामो भवतु। ओम शांति शांति शांति।